वासनया प्रवर्तमाने अस्मिन् संसारचक्रे नानायोनेषु चरित्वा केनापि भाग्य विशेषेण इदानीं मनुष्यजन्म प्राप्तवतः मम जन्म प्रवृत्तिः एतत् क्षणपर्यन्तं कृतानां नवविधानां महापातक उपपातक आदीनां सद्यः अपनोदन द्वारा श्रीमन्नारायण कैंकर्यार्थं मम दशपूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां नरक उत्तीर्य शाश्वत विष्णुलोक निवास सिद्ध्यर्थं श्री पद्मावती अलवेलुमंगा उभय कन्ययोः वेंकटेश्वर स्वामिनः कन्यादान महं करिष्यामि। कन्यादान समये गोदान भूदान हिरण्यदान सालग्रामदान षोडश महादानानि प्रत्याम्नाय हिरण्यदान तुभ्यमहं संप्रददे नमः।